ते प्रतिप्रसव है या सुख महा ध्यान है या सद्वृत्तया क्लेश मूलकर्म शयो दृष्टा दृष्टजन्म वेदनीया सती मूले तद्विपाक ुःखमगत द्रष्ट्रदृश्य संयोग हेये तो प्रकाशक्रियास्थितशील भूतेन्द्रियापर्गा दृश्य विशेषावेषलिंगिंगा गुणपर्वाणी दृशिमात्र शुद्ध भी प्रत्येन पश्य तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् संयोगः तस्य हेतुरविद्या तदभावात् संयोगाभावो हानन्तदृशेः कैवल्यं विवेकख्यातिरवि यस्य सप्तधा प्रांत भूमि प्रज्ञा योगांगानुष्ठानाद शुद्धि क्षये ज्ञान दीप्तिरा विवेक ख्याते यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान अहिंसा सत्यास्ते ब्रह्मचर्या परिग्रहाय

पक्षभावनम् अहिंसाप्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्म कथन्ता सम्बोधः सत्वशुद्धि संतोषादनुत्तम शौचास्वांगजुगुप्संसर्ग सशुसौमस्ग्र्यत्मशन्य सतोषादनुतम सुखलाभ काियरशुक्षपसुष्टदेवता समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेऽपि चतुर्थः ततः क्षीयते प्रकाशावरणं धारणासु च योग्यता मनसः चित्तस्वरूपानुकार प्रत्याहारः ततः जलोगसूत्रु द्वितय साधन